विश्वं विष्णुः पषट्कारो भूतभव्यभवत् प्रभुः भूतकृतभूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषसाक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थानुः भूतादिः निधिः अव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभुः शम्भुः आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तवष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्य भूगर्भ भूगर्भो माधव मधुसूदन ईश्वर विक्रमी धन्वी मेधावी विक्रम क्रम अमो दुराधर्श कृत कृति आत्म सुरेशन शर्मा विश्वरेता प्रजा अह संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिः अच्युतः वृषा कपिः अमेयात्मा सर्वयोगविनिः सृतः वसुः वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहु बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थानुः वरारोहो महातपाः सर्वकः सर्वविद्भानुः विश्वकसेनो जनार्दनः वेदो वेदविद् वेद अव्यङ्गो वेदाङ्गो वेद वेद लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षः कृता कृतः चतुरात्मा चतुर्व्यः चतुर्दृष्टः चतुर्भुजः भ्राजिष्णु भोजनम् भोक्ता सहिष्णुः जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः सङ्ग्रहसर्गो घृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अति इन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिः तमनो सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिन्हः सनधाता सन्धिमान अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिहा गुरुः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषोऽनिमिषः स्रग्वी वाचस्पतिः उदारथिः अग्रनहि न श्रीमान् न्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विभुः सत्कर्ता सकृतः साधुः जहन्नु नारायणो नरः असङ्ख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृतशुचिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नौकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः औजः तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुः भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवत् पवनः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैक महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित अनन्तजिता इष्टो विशिष्टः शिष्टेष्टः शिखण्डी न वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुः महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहत् भानुः आदिदेवः पुरन्दरः अशोकः तारनः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्तः पद्मि भेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृता महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान समिति विक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भव क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररद्विपरमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणतः प्रणवः पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थानुः प्रमाणं बीजमं व्ययम् अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः अभूर्धर्मयुपो महामखः नक्षत्रनेमिः नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च कृतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्मः सुघोषः सुखद सुहृद मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नाएका कृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्म धर्म धर्मी सदसत्क्षरम् अक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिहि सत्त्वस्थः सिन्हो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृतगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृभोक्ता कपीन्द्रो भूरि दक्षिणः अमृतपः सोमः पुरुजित पुरुसत्तमः विनयो जयः सत्यसन्धो दाशर्हः सात्वताम् पतिः जीवो विनयिता साक्षी मुकुन्दोऽमित विक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयो अन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेनः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्र गदाधरः वेधाः स्वाङ्गोचितः कृष्णो दृढः सङ्कर्ष अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुधन्वखण्डपरशुद्रा ऋणो द्रविणप्रदः दिविः स्पृक् सर्वदृका व्यासो वाचस्पतिः अयो निजः त्रिसामा सामगः साम निर्वाणम् भेषजम्भिषक संन्यास कृतछमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलिशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेम श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो नन्दि विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतः चक्षुर् नीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चष्मान कुम्भो अर्चष्मान कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरधः प्रद्युम् नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मान्यो ब्रह्मा कृतब्रह्मा ब्रह्मा ब्रह्मविविर्धनः ब्रह्माविद ब्रह्मा ब्राह्मणो ब्रह्मी ब्रह्मा ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महा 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 महाहविः स्तव यः स्तव प्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुं मनाहविः सद्गतिः सकृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः संनिवासः मुनह भूतावासो वासुदेवः सर्वासुनिलयो अनलः दर्पः दर्पदो दृप्तो अथा पराजितः विश्वमूर्तिः महामूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेक मूर्तिर्व्यक्तः शतमूर्तिः शतानः एको नैकः सवहकः किं यत्तत्पद्मनुत्तमम् लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गः चन्दनाङ्गधी वीरहाविषमः शून्यो घृताशरीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजोधन्यः सत्यमेधाधराधरः तेजोवृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिः चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्वासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतंतु स्तंतुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम महा। उद्भव सुंदर सुंदर रननाभ सुलोचन अर्को वाचस नृंगी जयंत सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः पर्जन्यः अनिलः अमृतांशो अमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रु जिच्छत्रुतापनः न्यग्रोधो औदुम्बरो अश्वथः चानुरान्ध्र निषूदनः सहस्राचिः सप्त जीवः सप्तैधाः सप्त वाहनः अमूर्तिर्नघो अचिन्तो भयकृत भयनाशनः अनुः बृहत् कृशः स्थूलो गुणभ्रूण्र्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राज्ञ वंशो वंशवर्धनः भारभृतकथि कथियो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अर्हः प्रियकृतप्रीतिवर्धनः विहायस विहाय स गतिर्ज्योतिः सुरुचिर्हुत रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो सुखदो नैकजोऽग्रजः अनिर्विन्नः सदा मर्षि लोकधिष्ठानमद्भुतः सनात सनातनतमः कपिल कपिर्व्ययः स्वस्ति दः स्वस्ति कृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमयोर्जित शासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीः जितमन्युः भयापः चतुरक्षो गम्भीरात्मा विधिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मीः सुविरो रुचिराङ्गदः जननो जन भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृतप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिकः भूर्भवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्ज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञे यज्ञभृक् यज्ञसाधनः यज्ञां कृत यज्ञगुह्यां मन्न मन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः समगायनः देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्क्रधन्वा गदाधरः रथाङ्गपानिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी शाङ्क्री शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिक्षतु